अर्वके वशवो नमः नवतक्षो रथकारे वशवो नमो नमः कुलालेभ्यः कर्मारे वशवो नमो नमो निखातेभ्यः पुञ्जिषे वशवो नमो नमः स्वनेभ्यो निगजवशवो नमो नमः शुभ्यः शुभदि वशवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपटिने च विश्वकेशाय च नमः सहस्राक्षाय च शतकन्मणे च नमो गिरीशाय च शिखराय च नमो वीडुष्टमाय च भूमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृदाय च सविते च नमो ज्ञाय च प्रथमाय च नमः आश्वये चाजिराय च नमः शीघ्राय च शिभ्याय च नमः ऊर्म्याय च वसन्याय च नमो नादेयाय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वयाय च परयाय च नमो मध्यमाय